अतीतः तं मूलाधारस्थितोऽसि नित्यं रुद्रात्मकः त्वां योगिनो ध्यायन्ति नित्यं तं ब्रह्मास्त्वं विष्णुस्त्वं रुद्रस्त्वम् इन्द्रस्त्वम् अग्निस्त्वं वायु सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्मपूर्वभुवस्वरं गणादिपुरमुच्चाय वर्णादितदनन्तरम् अनुस्वारपरतरा अर्धेन्द्रस्तं तारेण रुद्रम् एतत्तो ओम मनोज्योतिर्जुगदामाजय सबृहस्पतिर्यमिमन्त्रिणो त्वरिष्टं जज्ञं समिमं दधातु विश्वे देवासहि यमादयन्ता ओम प्रतिष्ठा ओम प्रचोदयात् एकदन्तं चतुरस्रं पाशं कुशधारणं रजनरुद्धं मत्स्यलिपितलं मोषकतलं रक्तं लम्बोदरं शिल्पकर्णकं रक्तवासनं रक्तगन्धालक्ताङ्गं रक्तपुष्पैः सुपूजितं भक्तानुगं जगत्कारणमोचितम् आविर्भूतं चतुष्टाब्दं पुरुषापरम् एवं ध्यायति नित्यं योगिनां नमो भ्रातपते नमो गणपते नमः प्रमथपते नमस्ते लंबोदराय एकदन्ताय विघ्ननाशिने शिवसुताय श्रीवर्धमूर्तये नमो नमः। ओम नमस्ते गणपते त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं भर्तासि त्वमेव सर्वं खलुदं ब्रह्मासि तं साक्षादात्मासि नित्यं ऋतं वच्मि अवसतं वच्मि अवत्वं माम् अववक्तारम् अवश्रोतारम् अवधातारम् अवधातारं नूचं न शिष्यम् अवपश्चात्तात् अवपुरस्तात् अवोत्तरात्तात् अवदक्षिणात्तात् अवचोर्ध्वात्तात् अवाधरात्तात् सर्वतो मां पाहि पाहि समन्तात् त्वं वाङ्मय संचिन्या त्वम् आनन्दमय ब्रह्ममय त्वं सच्चिदानन्दाद्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो ज्ञानमयोऽसि सर्वं जगदं तत्पूजायते विश्वे देवासहि यमादयन्ता त्वं भूमिरापो ननो नीलो नमः त्वं चत्वारि वाक्पदानि त्वं गुणत्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारस्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वां योगिनो ध्यायन्ति नित्यं तं ब्रह्मास्त्वं विष्णुस्त्वं रुद्रस्त्वम् इन्द्रस्त्वम् अग्निस्त्वं वायु सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्मपूर्वभुवस्वं गणादिपुरमुच्चाय वर्णनादितदनन्तरम् अनुसारपरतरा तारेण रुद्रम् एतत्तो मनुष्यरूपं नकारः पूर्वरूपम् अकारः मध्यरूपम् अनुस्वारशान्तरूपं बिन्दुरुत्तरूपं नादसन्धानं सहिता संधि सैषा गणेशविद्या गणकर्षि निसृत गायत्री छन्दः गणपतिर्देवता ओम गणपतये नमः। एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ति प्रचोदयात् एकदन्तं चतुरस्रं पाशं गजधारणं हृदञ्चोर्धं हस्तैर्बिभ्राणं मूषकध्वजं रक्तं लम्बोदरं शुभकर्णं मुक्तवासं रक्तगन्धालक्ताङ्गं रक्तपुष्पैः सुपूजितम् ओम प्रथमं वक्रतुण्डं एकदन्तं द्वितीयकं तृतीयं कृष्णपिङ्गाक्षं नमो भ्रातृ नमो गणपतये नमः प्रमथपते गणपति बप्पा मंगलमूर्ति गणपति बप्पा मंगलमूर्ति त्वं सर्वं खलुदं ब्रह्मासि त्वं साक्षादात्मासि नित्यं ऋतमस्मि सत्यं वच्मि अवत्वं माम् अवक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानोचां न वैशिष्यम् अवपश्चात्तात् अवपुरस्तात् अवोत्तरात्तात् अवदक्षिणात्तात् अवचोर्ध्वात्तात् अवाधरात्तात् सर्वतो मां पाहि पाहि समन्तात् त्वं वाङ्मय